सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मभास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते। सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजम्। श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोक पितामहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महासुरं ब्रह्म विष्णु महेश्वरम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं तेजपूज्यं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धुक पुष्पसङ्कासं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। विश्वेशं विश्वकर्तारं महातेजः प्रदीपनम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञान विज्ञान मोक्षदम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठे नित्यं ग्रहपीडा प्रणाशनम्। अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रवेर्दिने सप्त जन्म भवेद्रोगी जन्म कर्म दरिद्रता। स्त्रीतैल मधुमांसानि हस्तिजेत्तु रवेर्दिने न व्याधि शोक दारिद्र्यं सूर्यलोकं स गच्छति। इति श्री शिवप्रोक्तं श्री सूर्याष्टकं सम्पूर्णम्।